श्री आञ्जनेय नवरत्नमाला स्तोत्रम् माणिक्यं ततो रावणनीताया सीताया शत्रुकर्षणः येषा पदमन्वेष्टुं चारणाचरिते पथि मुत्यं यस्य त्वेतानि चत्वारि वानरेन्द्र यथा तव स्मृतिर्मतिर्धृतिर्दाक्ष्यं सकर्मसु न सीदति प्रवालम् अनिर्वेदा श्रियो मूलम् अनिर्वेदा परं सुखम् अनिर्वेदो हि सततं सर्वार्थेषु प्रवर्तकः मर्कतम् नमोऽस्तु रामाय सलक्ष्मणाय देव्ये च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमालनेभ्यः नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः पुष्यरागम् प्रियान्न सम्भवे दुःखम् अप्रियादधिकं भयम् ताभ्यां हि ये वियुज्यन्ते नमस्तेषां महात्मनाम् ईरकं रामः कमलपत्राक्षः सर्वसत्त्वमनोहरः रूपदाच्छिन्नसम्पन्नः प्रसूतो जनकात्मजः इन्द्रनीलं जयत्यतिबलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्य क्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः गोमेधिकं यद्यस्ते पतिशुश्रूषा यद्यस्ते चरितं तपः यदेवास्ते कपत्नीत्वं सीतो भव हनूमतः वैडूर्यं निवृत्य वनवासं तं त्वया सार्धमरिन्दमम् अभिषिक्तमयोध्यायां क्षिप्रं द्रक्ष्यसि राघवम् इति श्री आञ्जनेय नवरत्नमाला स्तोत्रं सम्पूर्णम्।